स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहम् पार्थप्रीत्यै पुनरपि मनागासितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविधायागतो भूः भद्रां भद्रां भवदवरजां कौरवेणात्यमानां त्वद्वाचा तामहृतकुहनाम् अस्करीशक्रसूनुः तत्र क्रुद्धं बलुमनुनयन् प्रत्यगासेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्यसेयीं राज्ञा मध्ये सपदि जहृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नामा प्रददुरथते देवसन्तर्तनाद्याः तत्सोदर्यां वरद भवतः सापि पैतृष्वसेयी पार्थाद्यैरप्रकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा शफरमवृता लक्ष्मणामद्रकन्याम् अष्टावीवं तव शवभवन् वल्लभास्तत्र मध्ये शुष्टोतत्वं सुरपतिगिरा भौमदुश्चेषितानि स्मृतायातं पक्षिप्रवर मधिरूढस्वमगमो वहन्नङ्के भामा मुपवनमिवारातिभवनं विबिन्धन् दुर्गाणि त्रुटितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषपुरा मकुरथाश्रोणितपुरं मुरस्वां पञ्चास्यो जलधिवनमद्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरामंशु भवता चतुर्दन्तैर्दन्तावला पतिभिरिन्धानसमरं रथाङ्केन चित्वा नरकमकरोत्तीर्णनरकं स्तुतो भूम्या राज्यं सपदि भगदत्तेशतनये गजं चैकं दत्त्वा प्रजिगयितनागान्निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलं भौमापाहृतकुण्डलं तददिते दातुं प्रयातो दिवं शक्राज्यैर्महितः समं दयितया जुस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोषयीदृश इति व्याख्यातुमेवाकृताः कल्पद्रुं सत्यभामा भवनभुवि सृजन् दृश्य साहस्य योषाः स्वीकृत्य प्रत्यगारं विहिता बहुवपुर्लालयन् केलिभेदैः आश्चर्यान्नारदालोकिता विविधगतिस्तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेशा भूयः सर्वासु कुर्वन्
दश दश तनयान् पाहि वातालयेश स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहं पार्थप्रीत्यै पुनरपि मनागासितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविधायागतो भूः भद्रां भद्रां भवदवरजां कौरवेणात्यमानां त्वद्वाचा तामहृतकुहनाम् अस्करीशक्रसूनुः तत्र क्रुद्धं बलुमनुनयन् प्रत्यगासेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्यसेयीं राज्ञा मध्ये सपदि जहृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नामा प्रददुरथते देवसन्तस्तनाद्याः तत्सोदर्यां वरद भवतः सापि पैतृष्वसेयी पाताद्यैरप्रकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा शफरमवृता लक्ष्मणामद्रकन्याम् अष्टावीवं तव शवभवन् वल्लभास्तत्र मध्ये सृष्टो तत्त्वं सुरपतिगिरा भौमदुश्चेषितानि स्मृतायातं पक्षिप्रवर मधिरूढस्वमगमो वहन्नङ्के भामा मुपवनमिवाराति भवनं विबिन्धन् दुर्गाणि त्रुटितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषपुरा मकुरथाश्रोणितपुरं मुरस्त्वां पञ्चास्यो जलधिवनमद्यादुदपतत् सचक्रे चक्रेण प्रगलितशिरामंशु भवता चतुर्दन्तैर्दन्तावला पतिभिरिन्धानसमरं रथाङ्केन चित्वा नरकमकरोत्तीर्णनरकं स्तुतो भूम्या राज्यं सपदि भगदत्तेशतनये गजं चैकं दत्त्वा प्रजिगयितनागान्निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलं भौमापाहृतकुण्डलं तददिते दातुं प्रयातो दिवं शक्राज्यैर्महितः समं दयितया जुस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोषयीदृश इति व्याख्यातुमेवाकृताः कल्पद्रुं सत्यभामा भवनभुवि सृजन् दृश्य साहस्य योषाहं स्वीकृत्य प्रत्यगारं विहिता बहुवपुर्लालयन् केलिभेदैः आश्चर्यान्नारदालोकिता विविधगतिस्तत्र तत्रापि गेहे
भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालये।